ॐ वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मनित्रयम् रौद्रारहन्ति जणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदाय कृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः वयं तावत् स्वरसम्बद्धानि सूत्राणि पठन्तः स्मः। तत्र एकादशः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। इदानीं तावत् द्वादशः पाठः आरब्धः भवति। तत्र च वयं फिट् सूत्रप्रकरणं पठामः। ततः कानिचन सूत्राणि पठिष्यन्ते। एतदस्ति फिट् सूत्रप्रकरणम् अथवा अयं फिट् सूत्रप्रकरणारम्भः। शान्तनवाचार्य विरचितानि इमानि फिट् सूत्राणि भवन्ति। फिषोऽन्त उदात्तः इति प्रथमं सूत्रम्। फिषः इति षष्ठ्यन्तम्, अन्तः इति प्रथमान्तम्, उदात्तः इति प्रथमान्तम्। फिट् फिषौ, फिट् फिड्, फिषौ फिषः, फिषं फिषौ फिषः, फिषा फिड्भ्यां फिड्भिः इत्यादीनि रूपाणि भवन्ति। फिट् अर्थात् प्रातिपदिकम्। पाणिनेः प्राग्वर्तिनाम् आचार्याणां प्रातिपदिकस्य संज्ञा एषा। तर्हि यत्किमपि प्रातिपदिकं भवतु तस्य प्रातिपदिकस्य अन्तः यः अस्ति सः उदात्तः भवति इत्युक्तम्। अस्य उदाहरणं प्रदत्तम् उच्चैः इति। आ, आ, तर्हि प्रकृते उच्चैस् इति प्रातिपदिकं वर्तते। उच्चैस् सकारस्य ऋत्वविसर्गादिकं भवति। चकारोत्तरवर्ती यः अकारः अस्ति सः फिषोन्तोदात्तः इत्यनेन सूत्रेण तत्र उदात्तः जायते। ततः अनुदात्तं पदमेकवर्जम् हा उ इति उदात्तः जायते खलु। शेषनिघातः अपि द्रष्टव्यः। अनुदात्तं पदमेकवर्जमित्यनेन चै ऐ इति स्वरितः न हा अनुदात्तः भवेत्। ततः उदात्तात् अनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि स्यात् इति अस्य सूत्रस्य विशेषः। स्पष्टम्? हम्म। द्वितीयं सूत्रं तत्र अस्ति छन्दसि च। एतत् सूत्रम् अग्रे अस्ति। पश्यामः। कानिचन सूत्राणि विहाय अग्रे अस्ति पञ्चम। मम एकः प्रश्नः अस्ति महोदय। आम् तत्र शान्तनवाचार्याः के इति। यतः तत्र तेषां सूत्राणां तत्र पाणिनिसूत्रेण एवं तत्र समत्वं तु अङ्गीकृतमस्ति ननु एवं तत्र सिद्धान्तकौमुद्याम् अन्तर्भाव्य। आम् तर्हि ते के इति तत्र किमपि ज्ञातुं शक्नुमः वा इति। नाम स्वरसम्बद्धा व्यवस्था उक्ता वर्तते। पाणिनीयव्याकरणस्य पूरकाणि इमानि सूत्राणि भवन्ति। पाणिनीयव्याकरणं पूर्तिं नयन्ति। यद्यपि पाणिनीयव्याकरणं पूरकमेव अस्ति आम् आम्। अस्तु, तथापि अतः तत्र नाम पाणिनेः रचनायाः पूर्वमेव तत्र शान्तनवाचार्यैः आमां रचितमिति वा? पूर्ववर्ती एव पूर्ववर्ती। अस्तु अस्तु। हम्म। एवमेव उदाहरणाय अणादयो बहुलम्। अणादिसूत्राणां रचयिता शाकटायनः, सः अपि पूर्ववर्ती एव। अतः स्वरप्रकरणस्य इतोपि सरलतया बोधाय शान्तनवाचार्येण विरचितानां फिट्सूत्राणां विषये अपि तत्र पठ्यते इत्यस्ति। ऐतिह्यं बालमनोरमाकारः किमपि न कथयन्नस्ति।
फिट्सूत्राणि अपाणिनीयानि अपि एतानि आद्युदात्तश्च उपसर्गादृधातु अवङ्स्फोटायनस्य इत्यादि सूत्रेषु भाष्यादौ व्यवहृतत्वात् नाम भाष्ये एतेषां सूत्राणां व्याख्यानं कृतमस्ति अविरुद्धत्वाच्च किञ्च अविरुद्धानि न सन्ति इमानि पाणिनीयं समर्थयन्ते अथवा पाणिनीयं पूर्णतां नयन्ति साधुत्वव्यवस्थापकानि भवन्ति इति अस्ति यत्तु पाणिनीयानि एव एतानि इति तन्न पाणिनीयानि इमानि न सन्ति वृषादीनां च वंशादीनां च इत्याभ्याम् आकृतिगणाभ्यां क्रमेण आद्युदात्तत्वात् अन्तदात्ततयोः ग्रामादीनां च प्रातिपदिकमित्युच्यते दाः प्रातिपदिकम् अस्तु अस्तु तदेव नाम स्वीक्रियते भाष्यादिषु एतेषाम् उल्लेखः भाष्यकारेण कृतः अस्ति अतः स्वीक्रियन्ते एतेषामपि महत्त्वमस्ति स्वरव्यवस्थायाः ज्ञानाय सम्यक् एवं खलु आम् महोदय। अग्रिमं छन्दसि च इति सूत्रं भवत्या प्रदत्तम् अस्ति सप्तमं दक्षिणस्य साधु क्षणमेकम् हा, छन्दसि च अत्रैव अस्ति प्रायः अष्टमं नवमं अत्र अस्ति पश्य छन्दसि च एतद् भवत्याः सूच्यनुसारम् एतत् सूत्रमहं पश्यन्नस्मि अत्र दशमं सूत्रम् एतदस्ति तर्हि अत्रापि एवमस्ति यत् एतस्य अर्थज्ञानाय इतः पूर्वं यत् सूत्रद्वयमस्ति तस्य सामान्यतया अर्थः ज्ञातव्यः दक्षिणस्य साधुः किं कथयति दक्षिणशब्दः यः अस्ति तस्य साधुः इत्यर्थे दक्षिण इति शब्दस्य अन्तिमः अच उदात्तः भवति इत्युच्यते स्वाङ्गाख्यायाम् आदिर्वा यदा सः दक्षिणशब्दः स्वाङ्गाख्यायां प्रयुज्यते स्वाङ्गं नाम स्वस्य अङ्गं स्वाङ्गं तदा तस्य आदिः विकल्पेन उदात्तः भवति नाम आदिरपि उदात्तः भवति पर्यायेण नाम एकस्मिन् पक्षे अन्तः अपि उदात्तः भवति इति इह दक्षिणस्य आद्यन्तौ पर्यायेण उदात्तौ स्तः तर्हि अयमेव दक्षिणशब्दस्य प्रसङ्गः छन्दसि च इति सूत्रे अपि अस्ति तर्हि स्वाङ्गाख्यायाम् आदिः वा विकल्पेन तत्र उदात्तः भवति इत्युक्तं तत्र छन्दसि च नाम वेदे अपि इदं भवति तर्हि वेदे अस्वाङ्गार्थमिदं नाम स्वाङ्गभिन्नार्थे तत्र दक्षिणशब्दस्य आदिः अच पर्यायेण उदात्तः भवति इति एतस्य सूत्रस्य अर्थः फलति उदाह्रियते दक्षिणः इह पर्यायेण आद्यन्तौ उदात्तौ इति नाम दक्षिणः इति शब्दे पर्यायेण नाम एकवारं दकारोत्तरवर्ती अकारः यः अस्ति सः उदात्तः भवति पुनः पक्षे अन्तिमः दक्षिणशब्दस्य अणकारोत्तरवर्ती यः अकारः अस्ति सः उदात्तः भवति तथा यदा यः उदात्तः भवति तम् उदात्तं विहाय अन्येषाम् अनुदात्तं पदमेकवर्जमित्यनेन अनुदात्तता गन्तव्या इत्यस्ति अत्र विशेषः एवं खलु तत्र साधुः इति कः अर्थः नाम दक्षिणशब्दस्य साधुः इत्यर्थे साधुः नाम निपुणः सः निपुणः कुशलः अस्तु अवगतं महोदय आम् अवगतम्। स्पष्टं खलु अग्रिमं सूत्रमस्ति भवत्याः सूच्यां घृतादीनां च इत्यस्ति छन्दस्य गृहाख्याख्या चेत् अत्र घृतादीनां च नक्षत्राणाम् अग्रे अस्ति एकविंशतितमं सूत्रम् अत्र अस्ति पश्य घृतादिगणे पठिताः ये शब्दाः तेषाम् अन्तः उदात्तः भवति इति एतस्य सूत्रस्य अर्थो भवति आम् तर्हि तत्र आम् घृतं मिमीक्षे घृतशब्दस्य यः अन्तिमः अकारः अस्ति तकारोत्तरवर्ती अकारः तस्य स अन्तः उदात्तः भवति इति
पश्चात् शेषनिघातः भवति। एवं खलु। घृतं मिमीक्षे आकृतिगणोऽयम् एकक्षणं किं कथयति। एतस्य सूत्रस्य विषये किमपि न उक्तमत्र। ज्येष्ठवृषस्य घृतं घृतमिति लघावन्ते इति आद्युदात्त एतु कृत्तिका इति विषये उच्यते घृतमिति न विषयस्य इति प्राप्ते घृतं मिमीक्ष न विषयस्य एकं सूत्रम् अस्ति पूर्वं पठितं वा पश्चादागमिष्यति वा न विषयस्य न विषयस्य तेन सूत्रेण अत्र आद्युदात्तता प्राप्ता भवति प्रायः हम्म, मृतादीनां च न विषयस्य एकं सूत्रम् एवमेव आरभ्यते अग्रे अस्ति न विषयस्यानिसन्तस्य हम्म आद्युदात्तता तेन प्राप्ता भवति अतः कृताज्ञां चैतन्येन अन्तोदात्तता विधीयते अन्यथा भिषोऽन्तोदात्तः इत्यनेनैव अन्तोदात्तता भवितुमर्हति खलु घृतादिनाम् इत्येतस्य सूत्रस्य कः विषयः तर्हि अग्रे वक्ष्यमाणस्य आद्युदात्तस्य एषः अपवादः अस्ति अतः अन्तोदात्तः इत्युच्यते घृतमित्यत्र अन्तः उदात्तः भवति पश्चात् शेषनिघातः भवति अन्येऽपि शब्दाः प्रयोगानुसारेण अत्र अन्तर्भाव्यन्ते इति महोदय तत्र कस्यायम् अपवादः इति स्पष्टं नास्ति। हा अग्रे सूत्रम् आगमिष्यति एकं न विषयस्य न विषयस्यानिसन्तस्य अस्तु अस्तु। न विषय न विषयस्य एतद् व्याख्याता कथयति अत्र पश्यतु न विषयस्येति प्राप्ते तेन किम् उच्यते तेन सूत्रेण? येन उच्यते नाम नपुंसकलिङ्गे यः शब्दः अस्ति तस्य अन्ते इस् इति प्रत्ययः यदि नास्ति आं हम्म, महोदय। तदा तस्य आद्युदात्तता भवति इति अस्तु महोदय। इति तस्य विषयः इति तस्य अर्थः भवतु एवमस्ति ततः भवत्याः ज्येष्ठकनिष्ठयोर्वयसि इति कथ्यते अन्त उदात्तः स्यात् ज्येष्ठ आह चमसा कनिष्ठ आह चतुरः हा ज्येष्ठकनिष्ठयोर्वयसि ज्येष्ठश्च कनिष्ठश्च ज्येष्ठकनिष्ठौ तयोः ज्येष्ठकनिष्ठयोः अङ्गुष्ठोदकवकवशानां छन्दस्यन्तः इत्यतः अन्तः इत्यनुवर्तते पिषोऽन्तुदात्त इत्यतः पिशः उदात्तः इति च अनुवर्तते तर्हि वयसि नाम वयोर्थे गम्यमाने यः ज्येष्ठशब्दः कनिष्ठशब्दश्च अस्ति तस्य अन्तः उदात्तः भवति इति भावः इति सूत्रस्य अर्थः भवति तत्र आ, ज्येष्ठ आह चमसा कनिष्ठ आह चतुरः उदाहरणे वृद्धस्य च इति इष्ठनि जादेशः इष्ठन् प्रत्ययः अस्ति खलु ज्येष्ठ इत्यत्र इष्ठन् कनिष्ठ कनिष्ठ ज्येष्ठ इत्यत्र इष्ठन् प्रत्यय कनिष्ठ इत्यत्र कः प्रत्ययः युवाल्पयोः कन्यासन्ति युवन् शब्दात् कनादेशः ज्यादेश अल्पस्य कन् कन् नाम अत्र नित् प्रत्ययान्तता वर्तते कस्य ज्येष्ठशब्दस्य निष्ठन् कनिष्ठ इत्यत्र कन् ज्यादेशः भवति अल्पस्य कन् प्रत्ययः अल्पस्य कन् इति आदेशः अल्पस्य कन् आदेशः कन् पुनः ज्य च न प्रशस्यस्य ज्य ज्य इति प्रशस्य शब्दस्य ज्यादेशः ज्य तस्य कन् इष्ठ ज्येष्ठ कनिष्ठ उभयत्र इष्ठन् प्रत्ययः एव अस्ति तत्तद्धितेषु ज्ञायते नाम ज्येष्ठशब्दे कनिष्ठशब्दे च इष्ठन् प्रत्ययः अस्ति स च नित् अस्ति नित्वात् नित्यादिर्नित्यमित्यनेन आद्युदात्तता प्राप्ता भवति परन्तु वयोर्थे गम्यमाने तत्र अन्तः उदात्तः भवेत् इति एतेन सूत्रेण उच्यते अतः ज्येष्ठ इत्यत्र अन्तः उदात्तः कनिष्ठ इत्यत्रापि अन्तः उदात्तः ततः शेषनिघातः भवति
अवगतं वा? आं महोदय। हम्म। वैशिष्ट्यश्रेष्ठ कनिष्ठोल्पिकः इह अस्तु तदेव कनिष्ठोल्पिक इह नित्वात् आद्युदात्तः एव। हैं? हाँ हाँ, प्रत्युदाहरणमस्ति खलु वयोर्थः यदि नास्ति तदा ज्येष्ठः श्रेष्ठः इत्यत्र नित्यादिर्नित्यमित्यनेन आद्युदात्तता भवत्येव। या आद्युदात्तता वयोर्थे गम्यमाने अपि प्राप्यमाणा आसीत्। तस्याः तु वयोर्थे गम्यमाने ज्येष्ठकनिष्ठयोर्वयसि इत्यनेन निषेधः। परन्तु वयोर्थः यत्र नास्ति तत्र तु आद्युदात्तता भविष्यत्येव इति भावः। कनिष्ठः अल्पिकः भवति तस्य पर्यायशब्दः उक्तः अस्ति तावदेव। प्रत्युदाहरणमपि स्पष्टम्। आं महोदय। अथादिः प्राक् शकटेः एतद् अधिकारसूत्रमस्ति अत्र पश्यतु द्वितीयपादस्य प्राय चत्वारि पादानि चत्वारः पादाः अत्र सन्ति। अथादिः प्राक् शकटेः नाम अग्रे एकं सूत्रम् आगच्छति शकटि शकट्योरिति शकटि शकट्योरक्षरमक्षरं पर्यायेण इति सूत्रं किञ्चन अग्रे आगमिष्यति चतुर्थाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रम् आगमिष्यति ततः पूर्वम् आदिः इति अधिक्रियते अधिकारोऽयं न? इतः परम् आद्युदात्तता वक्ष्यते शकटि शकट्योरिति यावत् नाम तत् सूत्रम् अस्ति ततः पूर्वं पूर्वम् आदिः अपि च एतत् सूत्रं किमस्ति चतुर्थपादस्य प्रथमं सूत्रमस्ति वयं कुत्र स्मः द्वितीयपादस्य प्रथमे सूत्रे वयं स्मः इति अधिकारसूत्रम् नाम इतः परम् आदिः उदात्तः कथयिष्यते अपवादः केचन मध्ये स्युः। हम्म। अग्रिमं भवत्याः सूत्रम् अस्ति ह्रस्वान्तस्य स्त्रीविषयस्य इति। तर्हि तत्र कथयति हा, ह्रस्वान्तस्य स्त्रीविषयस्य ह्रस्वः अन्ते यस्य सः ह्रस्वान्तः तस्य ह्रस्वान्तस्य स्त्रियाः विषयः स्त्रीविषयः तस्य स्त्रीविषयस्य फिषोन्तोदात्तः इति इत्यतः फिषः उदात्तः इति अनुवर्तते आदिः इत्यस्य अधिकारः अस्ति एव। तर्हि कः अर्थः इति चेत् ह्रस्वः वर्णः यस्य अन्ते भवति ह्रस्वान्तः सः शब्दः किञ्च स्त्रीलिङ्गविषयः भवेत् स्त्रीलिङ्गे च भवेत् तस्य आदिः अच उदात्तः भवति इति एतस्य सूत्रस्य अर्थः अवगन्तव्यः बलिः तनुः बलिः एषः शब्दः स्त्रीलिङ्गे भवति। हम्म। यः तु राक्षसः बलिः अस्ति सः सः तत्र तु बलिशब्दः पुल्लिङ्गे परन्तु बलिशब्दः पूजार्थे अस्ति। हम्म। अपि च वृद्धावस्थायां समुत्पन्नं शिथिलं शरीरचर्म तदपि बलिः इति उच्यते। अतः तादृशेषु पूजादिषु अर्थेषु चर्मादिषु अर्थेषु एषः बलिशब्दः स्त्रीलिङ्गे अस्ति ह्रस्वान्तश्च अस्ति अतः फिषोन्तोदात्तः इत्यनेन अन्तोदात्तता या प्राप्ता तां प्रबाध्य आदिर्दात्तता अत्र भवति तनुः इत्यत्र तनुशब्दः ह्रस्वान्तः अस्ति स्त्रीलिङ्गे अस्ति शरीरवाचकः तत्रापि आदिरुदात्तता भवति ततः यथा यथं शेषनिघातः बोद्धव्यः लि इत्यत्र इकारः अनुदात्तत्वात् स्वरितः भवति तनुः इत्यत्रापि उकारः अनुदात्तत्वात् स्वरितः भवति इति भावः स्पष्टम्। आं महोदय। एवमस्ति तृणधान्यानां च द्व्यषाम् इत्यस्य अग्रिमं सूत्रम् एतत् सूत्रम् अग्रे अस्ति प्रायः अत्र अस्ति पूर्वं पूर्वम् अत्र अस्ति अत्रैव अस्ति खलु तृणधान्यानां च द्व्यषाम् इति द्व्यष् अश् इति पूर्वाचार्याणाम् अचः संज्ञा अस्ति। हम्म। अतः द्व्यचाम् इत्यर्थः इति स्पष्टीकरोति। तर्हि अ, द्व्यचकाः ये सन्ति अथवा द्व्यचः ये सन्ति तृणवाचकाः धान्यवाचकाः च ये शब्दाः तेषाम् आदिः अच उदात्तः भवति इति एतस्य सूत्रस्य अर्थः। कुशाः तृणवाचकः शब्दः अस्ति काशाः तृणवाचकः शब्दः अस्ति माषाः धान्यवाचकः शब्दः अस्ति तिलाः धान्यवाचकः शब्दः अस्ति।
अतः एषु शब्देषु सर्वेष्वपि तत्र आदिः अच उदात्तः भवति। ततः यथा यथं शेषनिघातः स्वरितत्वविधानं च अत्र ज्ञातव्यम्। बह्वचान्तु गोधूमाः इत्यस्ति। बहवच अस्ति धान्यवाचकः गोधूमशब्दात् अत्र आदिरुदात्तः न भवति, अपि तु लघावन्ते द्वयश्च बह्वशो गुरुः इति अग्रे सूत्रं पठिष्यते, तेन मध्योदात्तता अत्र भवति। धकारोत्तरवर्ती ऊकारः उदात्तः भवति, ततः शेषनिघातादिकं यथा यथम् अत्र अवगन्तव्यम्। स्पष्टम् आं महोदय। इत्यस्ति। ततः अक्षस्यादेवनस्य इत्यस्य भवत्याः अग्रिमं सूत्रं पश्यामः। अक्षस्यादेवनस्य अक्षस्यादेवनस्य हा, अक्षस्यादेवनस्य अत्र अस्ति, पश्य। हा, एतत् किं कथयति? एतत् सूत्रं कथयति अक्षस्य षष्ठ्यन्तमस्ति, अदेवनस्य षष्ठ्यन्तमस्ति, नदेवनम् अदेवनं, तस्य अदेवनस्य न तत्पुरुषः वर्तते। आदिः फिषोऽन्त उदात्त इत्यतः फिषः उदात्तः इति च अनुवर्तते। कोऽर्थः? शेषपूर्णेन सूत्रार्थः उक्तः अस्ति। आदिरुदात्तः न अक्षशब्दः यदा अदेवनार्थे प्रयुज्यते, देवनं नाम द्यूतक्रीडा, तद्भिन्नार्थे यदा अक्षशब्दः प्रयुज्यते तदा तस्य आदिः अच उदात्तः भवति इति अर्थः। उदाहरणमस्ति तस्य नाक्षः, तर्हि न अक्षः, अक्ष इत्यत्र क्ष अ इति यः अस्ति सः उदात्तः भवति। ततः शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति च भवति। देवनार्थे, देवने तु अक्षैर्मादीभ्यः इत्यस्ति। देवनार्थे तु तत्र अन्तोदात्तता भवति, आद्युदात्तता न भवति। देवनार्थे वा अद्युदात्तता भवति इति भावः। स्पष्टम्? आं महोदय। अग्रे अस्ति छन्दसि च इति पुनः एकं सूत्रम् आगतं। पश्यामः कुत्र अस्ति। छन्दसि च हम्म, हम्म, छन्दसि च धान प्रायः द्वितीये पादे एकम् अस्ति। राटं अत्र अस्ति खलु। छन्दसि च इति हम्म। अमकरार्थः आरम्भः, तर्हि गतसूत्रमपि किञ्चित् द्रष्टव्यं स्यात्। मकरवरूढ मकर वरूढपारेवतवितस्ते क्ष्वार्जिद्राक्ष कलोमा काष्ठा पेष्ठा काशीनामादिर्वा। मकरादयः ये शब्दाः सन्ति येषाम् आदिः द्वितीयः वा उदात्तः इति उच्यते। हम्म। येषु शब्देषु यः आदिः अस्ति सः अथवा यः द्वितीयः अस्ति सः पर्यायेण, नाम एकवारम् आदिः अपरस्मिन् पर्याये मध्य द्वितीयः यः अच् अस्ति सः पर्यायेण उदात्तः भवति। तर्हि छन्दसि अपि भवति अमकरार्थः। तर्हि हम्म मकरादयः ये शब्दाः गते पाठे पठिताः तद्भिन्नाः ये शब्दाः सन्ति तेषु शब्देषु अपि लक्ष्यानुसारं क्वचित् प्रथमः द्वितीयः वा अच् उदात्तः भवति, तदेव उक्तं। लक्ष्यानुसारात् आदिः द्वितीयं च उदात्तं ज्ञेयम् इत्यस्ति। उदाहरणं तु नैव प्रदत्तं, तर्हि उदाहरणानि द्रष्टव्यानि। कौमुद्यां तु न दृश्यन्ते, व्याख्यात्र दत्तं स्यात् वा पश्यामि। मकरः अनया शायन न दत्तं तर्हि वयमपि किमर्थं चिन्तां कुर्मः। अस्तु वा? लक्ष्यानुसारं लक्ष्यं कुत्र अस्ति वेदे तद् द्रष्टव्यम्।
सम्यक्। आम् महोदय। हम्म। सुगन्धितेजनस्य तेवा इत्यस्ति। हा, अग्रिममेव सूत्रमस्ति खलु। हम्म, कर्मादीनां च ततः सुगन्धित सुगन्धितेजनस्य तेवा कोऽर्थः इति चेत् सुगन्धितेजन इति शब्दः क्वचित् वेदे प्रयुक्तः। हम्म। आदिः द्वितीयं ते शब्दश्चेति नाम सुगन्धितेजन इति यत् प्रातिपदिकं वर्तते तस्य आदिः अच् द्वितीयः अच् अपि च ते इति शब्दः यः अस्ति एते पर्यायेण उदात्ताः भवन्ति। सुगन्धितेजनाः इत्यत्र एकवारं सु इत्यत्र सकारोत्तरवर्ती उकारः उदात्तः भवति। तर्हि क्वचित् एषः उदात्तः नास्ति, द्वितीयः गकारोत्तरवर्ती अकारः उदात्तः भवति। क्वचित् एषोऽपि नास्ति, तेजना इत्यत्र तकारोत्तरवर्ती एकारः उदात्तः भवति इति कथनस्य अभिप्रायः। सम्यक्। हरिः ओम्। आम् महोदय, तत्र म्यूट् एव न अन्म्यूट् एव न जातम्। अस्तु अस्तु, स्पष्टं खलु। हा, स्पष्टं स्पष्टं तत्। हम्म। ततः शकटिशकट्योः। अस्तु तर्हि श्वः वयम् अग्रिमदशसूत्राणि अस्य पठित्वा समापयिष्यामः। सम्यक् शक्यते। आम् महोदय, आम् महोदय। तर्हि अद्य अलमेतावता इति चिन्तयामि। कश्चन अस्तु महोदय। अस्तु, मङ्गलं कुर्मः। ॐ श्रौत्रारहन्ति चणैर्मुण्यैर्महर्षिभिः हृदिं तोष्टुयमनमोऽप्यपुनो विभ्रविजयतेतरा पूर्वार्थे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नरेभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवं च स्वरसम्बद्धं प्रकरणं तत्र फिट् सूत्रेषु कानिचन सूत्राणि वयं पठितवन्तः। द्वादशः च पाठः अस्माकं क्रमे प्रवृत्तः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अग्रिमकक्षायां श्वः पुनः मिलामः। सर्वेभ्यः नमस्कारः। शुभरात्रिः।